नमस्सर्वेभ्यः सुस्सायं च। अद्य आगमेषु शक्तिस्वरूपं पठामः। सर्वसम्प्रदायेषु साधना द्विविधा, बहिरङ्गा अन्तरङ्गा च। बहिरङ्गे सार्वभौमविधिविधानस्य प्रामुख्यं वर्तते। तस्य विधिविधानस्य निमित्तः सर्वसाधारण अधिकारी स्वभावतः उन्मुक्तः भवति। अस्याः साधनायाः प्रकाशकग्रन्थः निगमः अर्थात् वेदः विद्यते। अन्तरङ्गसाधनायां विधिविधानाय विशिष्टाधिकारिणाम् आवश्यकता वर्तते। अस्याः साधनायाः बोधकग्रन्थः आगमः अर्थात् तन्त्रः वर्तते। भारतस्य संस्कृतिः उभयाश्रिता निगमागममूलका अस्ति। कामकलाविलासे शक्तेः स्वरूपम् अस्ति। सा जयति शक्तिराद्या निजसुखमय नित्यनिरुपमाकारा भाविचराचरबीजं शिवरूपं विमर्श निर्मलादर्श। तन्त्रशब्दस्य व्युत्पत्तिः तन् धातोः ष्ट्रन् प्रत्ययेन भवति। तन् धात्वर्थः विस्तारो वर्तते। तन्यते विस्तार्यते ज्ञानम् अनेन इति तन्त्रम्। तन्त्रस्य निरुक्तिः शैवसिद्धान्तस्य प्रख्यातः तन्त्रग्रन्थः कामिक आगम इत्यस्य अनुसारं तनोति विपुलानर्थान् तन्त्रमन्त्रसमन्वितान् त्राणं च कुरुते यस्मात् तन्त्रमित्यभिधीयते। तन्त्रस्य व्यापकार्थः वर्तते शास्त्र सिद्धान्त अनुष्ठान विज्ञान विषयकाः ग्रन्थाः। महाभारते न्यायधर्मशास्त्र योगशास्त्रादिशास्त्रेभ्यः तन्त्रशब्दः प्रयुक्तः अस्ति। शङ्कराचार्यः साङ्ख्यदर्शनाय तन्त्रस्य प्रयोगः कृतवान्। स्मृतिश्च तन्त्राख्या परमर्षि प्रणीता। तन्त्रशब्दस्य सङ्कुचितार्थः वर्तते लोकव्यवहारे अभीष्टः मन्त्रकीलककवचादयः समन्वितः एकः विशिष्टसाधनमार्गस्य उपदेशं ददाति तन्त्रम्। वाचस्पतिमिश्रः योगभाष्ये तन्त्रस्य द्वितीयं नाम आगमस्य अर्थः कृतवान्। आगच्छन्ति बुद्धिमारोहन्ति यस्मात् अभ्युदय निःश्रेयसोपायाः सः आगमः। शक्तिः इत्यस्य अर्थः भवति परमशिवः ब्रह्मणि अपृथक् सिद्धात्मकविशेषणं वर्तते। शक्तिविशिष्टाद्वैतमते या शक्तिः सा सूक्ष्मचित् अचित् विशिष्टा शक्तिः एवं स्थूलचित् अचित् विशिष्टा शक्तिः नामिके द्वे भेदे स्तः। सूक्ष्मचिदचित् विशिष्टा शक्तिः स्थूलचिदचित् विशिष्टा शक्तिः। शिवशक्तौ अभिन्नसम्बन्धः वर्तते। शक्तिः परशिवब्रह्मणि अत्यन्तगुप्तरीत्या निवसति। सर्वदर्शनसङ्ग्रहस्य शाङ्करदर्शने शाक्तसम्प्रदाये मायाशक्तिः विवेचनं वर्तते। केचन शाक्ताः शक्तिं मायाशब्दार्थभूतां जगत्कारणत्वेन अङ्गीकृतां सत्य
शक्त्याम् अभ्युपेत्य मातुलिङ्गगदाखेलविधारिणी महालक्ष्मीः तस्याः प्रथमावतारः इति वर्णयन्ति। सा च कालरात्रिः सरस्वतीति द्वे शक्ति उत्पाद्य ब्रह्मणं पुरुषं श्रियं च स्त्रियम् उत्पादयामास। स्वयं मिथुनं जनयित्वा स्वसुतम् अप्याह अहमिव युवामपि मिथुनमुत्पादयत इति। ततः कालरात्रिर्महादेवं पुरुषं स्वरां स्त्रियं च जनयामास। सरस्वती च विष्णुं पुरुषं गौरीं च स्त्रियम् उदपादयम्। ततः च आदिः विवाहम् अकारयच्च। एवं ब्रह्मणे स्वरां विष्णवे श्रियं शिवाय गौरीं दत्त्वा शक्तियुक्तानां तेषां सृष्टिस्थितिसंहाराख्यानि कर्माणि प्रत्यपादयत् इति। परा प्रकृतिसाधनस्य उपक्रमः ब्रह्मसाधनेन तेज बुद्धि बल ऐश्वर्यादीनां वृद्धिः जायते। मम प्रीतिकरं देवलोकानां हितकारकम् एवं ब्रह्मसायुज्यं प्राप्यते। जगन्नियन्तुः परमात्मनः स्वयं प्रकाशस्य सच्चिदानन्दरूपस्य परब्रह्मणः शक्तिस्वरूपमायाद्वारा जगत्कर्तृत्वेन व्यापारवत्वं प्रतीयते। तथैव तस्य कार्यस्वरूपस्य अखिलस्य चराचरस्य महतः जगतः अपि व्यापारवत्वं स्वाभाविकम् एव। श्रीमतः भगवतः नारायणस्य भगवती शक्तिः अहं ममेतिवत् ततः अभिन्नापि शास्त्रकारैः द्विविधा विभक्ता। एका अज्ञानजननी अविद्या इत्युच्यते। द्वितीया च ज्ञानजननी विद्या इत्यभिधीयते। त्रिगुणमयी ब्रह्मशक्तिः स्वतमोगुणप्रभावात् अविद्यारूपेण जीवान् बन्धनदशां नयति। पुनः इयमेव सत्त्वगुणमयी सति विद्यारूपमादधाना जीवान् मुक्तिपदं प्रतिष्ठापयति। अथ असौ कारणशक्तिरूपिणी भूत्वा ब्रह्मविष्णुमहेश्वरात्मकान् त्रिदेवान् ब्रह्माण्डं सृष्टिस्थितिलयसम्पादनाय प्रसूते। शक्तेः साधनैव शक्तिमतः लक्षणं विद्यते। हे प्रभो, मम साधनायाः को विधिः? कस्य मार्गस्य अवलम्बनं करणीयं भवेत्? किं साधनं तस्य मन्त्रं किम्? ध्यानपूजादिकं च किम्? इत्यादयः जनकल्याणाय कथं सार्थकं भविष्यति इति सविस्तरेण कथय। भवानेव सद्वैद्यः उपदेष्टा च अस्ति। हे देवी, त्वं परब्रह्मणः साक्षात् परमा प्रकृति शक्तिः स्यात्। इदं सम्पूर्णसंसारः तव उत्पन्नः अभूत्। हे शिवे, त्वं समस्तजगतः जननी असि। इदं स्थूलसूक्ष्मस्थावरजङ्गमस्वरूपसम्पूर्णसृष्टिः सम्पूर्णविद्या अस्माकं सर्वे तव उत्पन्नाः अभूत्। महानिर्वाणतन्त्रे शक्तेः स्वरूपं नामरूपभेदश्च वर्णितमस्ति। यथा इति देव्या वचः श्रुत्वा देवदेवो महेश्वरः उवाच परया प्रीत्या पार्वतीं पार्वतीपतिः
शृणु देवि महाभागे तवाराधनकारणं तव साधनतो येन ब्रह्म सायुज्यमश्नुते त्वं परा प्रकृतिः साक्षात् ब्रह्मणः परमात्मनः त्वत्तो जातं जगत् सर्वं त्वं जगज्जननी शिवे महदाद्यनुपर्यन्तं यदेतत् सचराचरं त्वयैवोत्पादितं भद्रे त्वदधीनमिदं जगत् त्वमाद्या सर्वविद्यानाम् अस्माकमपि जन्मभूः त्वं जानासि जगत् सर्वं न त्वां जानाति कश्चन त्वं काली तारिणी दुर्गा षोडशी भुवनेश्वरी धूमावती त्वं बगला भैरवी छिन्नमस्तका त्वमन्नपूर्णा वाग्देवी त्वं देवी कमलालया सर्वशक्तिस्वरूपा त्वं सर्वदेवमयी तनुः त्वमेव सूक्ष्मा स्थूला त्वं व्यक्ताव्यक्तस्वरूपिणी निराकारापि साकारा कस्त्वां वेदितुमर्हति उपासकानां कार्यार्थं श्रेयसे जगतामपि दानवानां विनाशाय धत्से नानाविधास्तनूः चतुर्भुजा त्वं द्विभुजा षड्भुजाष्टभुजा तथा त्वमेव विश्वरक्षार्थं नानाशास्त्रास्त्रधारिणी संस्कृतवाङ्मये नानाविधप्रमाणेन शक्तिस्वरूपस्य ज्ञानः भवति। विशिष्टाद्वैतवादिनः नैयायिकः शिवशक्त्योः शक्तित्वसंज्ञामासादयति कथ्यते यथा शक्तिविशिष्टाद्वैतदर्शने शिवशक्त्योः विनाभावसम्बन्धः कथ्यते। नैयायिकः ययोः द्वयोः एकम् अपराश्रितमेव तिष्ठति तदुभयोः सम्बन्धः समवायः कथ्यते इत्येवं सर्वत्रैव शक्तिशक्तिमतोः अभेदः तादात्म्यं समवायः वा वाच्यः अभेदं च अनुपश्यन्ति योगिनः तत्त्वचिन्तकाः। शिवागमप्रमाणात् सदाशिवः क्रियाशक्त्या सम्बन्धितामात्मानं सर्वकर्ताहम् इति मनुते तदा शक्तित्वसंज्ञामासादयति। कूर्मपुराणेऽपि भेदाभेदसम्बन्धः श्रूयते। एषा शक्तिः शिवा ह्येतच्छक्तिमानुच्यते शिवः शक्तिशक्तिमतोर्भेदं वदन्ति परमार्थतः। सृष्टेः आदौ शक्तिः तमोरूपायाः प्रकृतिरूपायाः च विद्यमाना अस्ति। परब्रह्मणः सिद्धिं कर्तुमिच्छया शक्तिः जगतः सृष्टिं करोति। महत्तत्त्वतः पृथ्वी पर्यन्त सर्वमहाभूतया त्वया सृष्टमिदं जगत्। सर्वकारणकारणं ब्रह्म निमित्तमात्रं सत्स्वरूपं सर्वव्यापी च शक्तिरेव वर्तते। सा सत्यस्वरूपा वर्तते। सा आद्यन्तात् रहितः सृष्टिः पालनं प्रलयकर्तुं च अस्ति।
संसारस्य संहारकः महाकालः तव रूपं महासंग्रामसमये कालः सर्वं ग्रसिष्यति महाकालस्य कलनात् त्वमाद्या कालिका परा तत्र रूपमेव विद्यते महाकालस्य कलनात् त्वमाद्या कालिका परा तव रूपमेव विद्यते यथा त्वं साकारापि निराकारा मायया बहुरूपिणी स्यात् त्वं सर्वादिरनादिस्त्वं कर्त्री हर्त्री च पालकम् कर्त्री हर्त्री च पालिका च इति। एवम् आगमशास्त्रे शक्तिस्वरूपं वर्णितं। धन्यवादः।